जय जगन्नाथ। अथ चतुर्दश अध्याय गुणत्रय विभागयोगो। परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञन्त्वा मुनयः सर्वे परं सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम सामर्थ्यागतः स्वर्गपि न जायन्ते प्रलय न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति जाः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता। सत्त्वं रजस्तमिति गुणाः प्रकृतिसम्भवः निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ। रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानं विद्धि मोहं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानं मृत्यो तु तमः प्रमादे संजयत्युत। रजस्तमश्च विभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहस्मिन् प्रकाशोपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा रजस्युतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशप्रवृत्तिश्च प्रमादो मोहो एव च तमस्युतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं जाति देहभृत् तदोत्तमविदां लोकान् नलं प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजस्तस्तु फलं दुःखं ज्ञानं तमसः फलम्। सत्त्वात् संजायते ज्ञानं रजसो लाभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तमसः। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टुं न पश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति।